देवानां पत्नीरुषतीरवन्तु नः प्रावन्तु नस्तु दैवे वाजसादये याः पार्थिवासो या अपामविव्रते तानो देवी सुहवाः शर्म यच्छता उदग्नाभियन्तु देवपत्नीः इन्द्राण्यग्नायश्विनीराड आरोदसी वरुणानि शृणोतु प्रियन्तु देवीर्यऋतुर्जनीनाम् शर्मलोकाग्रहपतिः सराजाः विश्वा वेदजनिमा जातवेदाः वेदानामुदयो मत्यानाम् यदिष्ठः स प्रयजतामृताः वयमुत्वा गृहपते जनानाम् अग्ने अकर्म समिधा बृहन्तम् अस्थूरिणो गार्हपत्यानि सन्तु विघ्नेन नस्तेजसा सगोषिषाधि शतमानं भवति शतायः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। स्वस्ति मंत्रार्थास्त्या सफला सन्तु भवन्तु श्रीमन्तो महान्तो अनुगृह्णन्तु वेदोक्तं परिपूर्णमायुष्याभिवृद्धिरस्तु। श्री विश्वावसुनाम संवत्सरे सर्वेषां सांगसपरिवार समेत श्री सीतारामचंद्र स्वामी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु।